श्री श्रीगणाधिपञ्चरत्नम् सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रियापहरिं जयन्ति यत्पदार्चका नमामितं गणाधिपं कृपापयः पयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतं सरिसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जता जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं पद्मपूजितं प्रकाशितात्वतत्त्वकं नमाम्यहं गणादिपम् नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृता सुरव्रजं कराम्बुजोल्लसृणिं विकारशून्यमानसै हृदा सदा विभावितं मुदा नमामि विघ्नपं क्षमापनोदनक्षमं समाहितान्तरात्मनां सुमाभिदिभिः सदार्चितं क्षमानिधिं गणादिपम् रमाधवादिपूजितं यमान्तकात्मसम्भवं शमादिषड्गुणप्रदं नमाम्यहं विभूतये गणादिपस्य पञ्चकम् ऋणाबीभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये भवन्ति ते विदाम्पुरः प्रगीतवैभवाजवात् चिरायुषोदिकश्रियः सुसूनवो न संशयः इति श्रीगणाधिपपञ्चरत्नं सम्पूर्णम्